श्रीनारायणाष्टाक्षरी स्तुति ॐ नमः प्रणवार्तार्थलसूक्ष्मसराक्षर व्यक्ताव्यक्तकलातीत ओङ्काराय नमो नमः नमो देवादिदेवाय देहसञ्चारहेतवे दैत्यसङ्घविनाशाय नकाराय नमो नमः मोहनं विश्वरूपं च शिष्टासारसुपोषितं मोहविद्वंसकं वन्दे मोकाराय नमो नमः नारायणाय ना नव्याय ना नरसिंहाय ना नामिने नादाय नादिने तुभ्यं नाकाराय नमो ना नमः रामचन्द्रं रघुपतिं पित्रा परिपालकं कौसल्यातनयं वन्दे राकाराय नमो नमः यज्ञा यज्ञम्याय यज्ञाकूपिनेणे तोभ्यँ यकारा नमो ना नम नाकारम लोक विख्याजन्मलप्रदम प्रदम वंदे नकारा नमो नम यज्ञकर्त्रे यज्ञभर्त्रे यज्ञरूपाय ते नमः सुज्ञानगोचरायस्तु यकाराय नमो नमः इति श्रीनारायण अष्टाक्षरी स्तुति सम्पूर्णम्